अभी नमा बोलेगा। हरि ओम तत्सदोम तत्सद विष्णुर्विष्णुर्विष्णु श्रीमद्भगवतो महापुराण पुरुषोत्तमस्य विष्णोराज्ञाः प्रभुतमानस्य अद्य श्री ब्राह्मणोग्नि द्वितीयप्रातेः श्री श्वेतवारः कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगस्य प्रथमचरणे गुरुलोके भटवर्षे वर्तखण्डे आर्यवर्तैकदेशान्तर्गतः अभिमुक्त वाराणसी क्षेत्रे आनंदवने गौरीमुखे त्रिकंटके विराजिते भागीरथ्याः पश्चिमदिग्भागे दशाश्रुतघट्टे पुण्यभूमौ अद्यः पिङ्गलनाम संवत्सरे श्रीसूर्ये दक्षिणायने पौषमासे कृष्णपक्षे षष्ठम्यायं शुभपुण्यतिथौ अद्यः शनिवासरे शुभरास्ते श्रीसूर्ये शुभरास्ते चन्द्रमसे अन्येषु ग्रहेषु यथा यथा राशि स्थानपितेषु सत्सु एवं ग्रह गुणगणविशेषेण विशिष्टायम् अद्यः अमुकगोत्रोत्पन्नः अमुकनाम्नः ममः श्रुतिस्मृतिपुराणोक्तपुण्यफलप्राप्त्यर्थं मम सकुटुम्बस्य